अयं कुंभ अथ कुंभके नवायुना अथ कुंभके नवायुना अधो मुखस्थन्नाभिपद्ममुन्नमय्यः उद्घाट्य तस्योपरि मनसा पीठं परिकल्प्य तस्मिन् वनमालादिदिव्यभूषणभूषितं पीताम्बरधरं चतुर्बाहुं श्रीभूमिनीडासहितम् उद्धृतानेकदिव्यायुधधरं भगवन्तं मूलवेरादागतं ध्यात्वा स्वागतं देवदेवेश हृत्पद्मे सन्निधिं भज गृहाण मानसे पूजां यथार्ह परिभावितां इति मनसा विज्ञाप्य भगवन्तं सुप्रसन्नं मत्वा सन्निधिमुद्रां सन्निरोधमुद्रां सां मुख्यमुद्रां च प्रदर्शयन् सम्प्रार्थ्य अष्टाक्षरविद्यया देहे मन्त्रन्यासषडङ्गन्यासौ च मृतं ध्यात्वा सम्भाव्य किरीटवनमालादिसर्वमुद्राः मनसि प्रदर्श्य मधुपर्कं निवेद्य देवं स्नानासने स्थितं अभ्यङ्गनादि स्नानं स्मृत्वा ततो मानसे अलङ्कारासने सुखासीनं विभाव्य किरीटाद्यैर्भूषितं ध्यात्वा छत्रादिधूपदीपान्तं मनसा दर्शयित्वा मानसे भोज्यासने सुखासीनं भगवन्तं सम्प्रार्थ्य खाद्यचोषलेह्यपेयादिभियुतं चतुर्विधमन्नं देवाय विनिवेदितं मत्वा अनन्तरं मनसि होमं कुर्यात् हृदयकमले चिदग्निमुत्पाद्य हृदयकमले चिदग्निमुत्पाद्य त्रिकोणकुण्डे त्रिकोणकुण्डे अष्टाक्षरविद्यया नारायणात्मकं ध्यात्वा त्रिकोणकुण्डे अष्टाक्षरविद्यया नारायणात्मकं ध्यात्वा व्याहृत्याहुतिः इति चतुष्टयं कृतं मत्वा इति चतुष्टयं कृतं मत्वा विशीर्षकमित्यग्निं ध्यात्वा ॐ रं अग्नये नमः इत्यग्निमन्त्रेण गन्धपुष्पाक्षतैरर्चितम्
इत्यग्निमन्त्रेण अग्निं गन्धपुष्पाक्षतेरर्चितम् इत्यग्निमन्त्रेणाग्निं गन्धपुष्पाक्षतेरर्चितम् इत्यग्निमन्त्रेणाग्निं गन्धपुष्पाक्षतेरर्चितम् मूलमन्त्रेण परिषिञ्चितं मत्वा मूलमन्त्रेण परिषिञ्चितं मत्वा मूलमन्त्रेण परिषिञ्चितं मत्वा विशेषगमित्यग्निं ध्यात्वा ॐ ब्रह्मग्नये नमैति अग्निमन्त्रेण अग्निं गन्धपुष्पाक्षतैरभ्यर्चितं मूलमन्त्रेण परिषिञ्चितञ्च मत्वा द्विशीर्षकमित्यग्निं ध्यात्वा ॐ ह्रं अग्नये नमः इत्यग्निमन्त्रेणाग्निं गन्धपुष्पाक्षतेरर्चितं मूलमन्त्रेण परिषिञ्चितं मत्वा द्विशीर्षकमित्यग्निं ध्यात्वा ॐ ह्रं अग्नये नमः इति अग्निमन्त्रेणाग्निं गन्धपुष्पाक्षतेरर्चितं मूलमन्त्रेण परिषिञ्चितं मत्वा द्विशीर्षकमित्यग्निं ध्यात्वा ॐ ह्रं अग्नये नमः इत्यग्निमन्त्रेणाग्निं गन्धपुष्पाक्षतैरर्चितं मूलमन्त्रेण परिषिञ्चितं मत्वा अग्निमध्ये योगपीठे भगवन्तं विचिन्त्य अग्निमध्ये योगपीठे भगवन्तं विचिन्त्य अग्निमध्ये योगपीठे भगवन्तं विचिन्त्य हृदयकपदे चिदग्नि उत्पाद्य त्रिकोणे कुण्डे अष्टाक्षरविद्यया नारायणात्मकं ध्यात्वा युद्धप्रक्षेपणाधाराहुतिः आद्यभागाहुतिः व्याहृत्याहुतिः इति चतुष्टयं कृतं मत्वा द्विशीर्षकमित्यादिना इत्यग्निं ध्यात्वा अग्निमध्ये योगपीठे भगवन्तं विचित्य सुविधाष्टकेन आहुतिः हृदयकमले चिदग्निमुत्पाद्य त्रिकोणे कुण्डे अष्टाक्षरविद्यया नारायणात्मकं ध्यात्वा युद्धप्रक्षेपणाधाराहुतिः आज्यभागाहुतिः व्याहृत्याहुतिः इति चतुष्टयं कृतं मत्वा द्विशीर्षकमित्यग्निं ध्यात्वा ॐ ह्रं अग्नये नमः इत्यग्निमन्त्रेणाग्निं गन्धपुष्पाक्षतेरर्चितं मूलमन्त्रेण परिषिञ्चितं मत्वा अग्निमध्ये योगपीठे भगवन्तं विचिन्त्य समिधाष्टकेनाहुतिः हृदयकमले चिदग्निमुत्पाद्य त्रिकोणे कुण्डे अष्टाक्षरविद्यया नारायणात्मकं ध्यात्वा युद्धप्रक्षेपणाधाराहुतिः आज्यभागाहुतिः व्याहृत्याहुतिः इति चतुष्टयं कृतं मत्वा द्विशीर्षकमित्याग्निं ध्यात्वा ॐ ह्रं अग्नये नमः इत्यग्निमन्त्रेणाग्निं गन्धपुष्पाक्षतेरर्चितं मूलमन्त्रेण परिषिञ्चितं मत्वा अग्निमध्ये योगपीठे भगवन्तं विचिन्त्य समिधाष्टकेनाहुतिः हृदयकमले चिदग्निमुत्पाद्य त्रिकोणे कुण्डे अष्टाक्षरविद्यया नारायणात्मकं ध्यात्वा युध्मप्रक्षेपणाधाराहुतिः आज्यभागाहुतिः व्याहृत्याहुतिः इति चतुष्टयं कृतं मत्वा द्विशीर्षकमित्यग्निं ध्यात्वा ॐ ह्रं अग्नये नमः इति अग्निमन्त्रेणाग्निं गन्धपुष्पाक्षतेरर्चितं मूलमन्त्रेण परिषिञ्चितं मत्वा अग्निमध्ये योगपीठे भगवन्तं विचिन्त्य समिधाष्टकेनाहुतिः चरुणा पुरुषसूक्तेन षोडशाहुतिः आज्याहुतिः सुविधाष्टकेनाहुतिः च
चरुणा पुरुषसूक्तेन षोडशाहुतिः आज्ञाहुतिः समिधाष्टकेनाहुतिः चरुणा पुरुषसूक्तेन षोडशाहुतिः आज्ञाहुतिः समिधाष्टकेनाहुतिः चरुणा पुरुषसूक्तेन षोडशाहुतिः आज्ञाहुतिः स्विष्टकृत्प्रायश्चित्ताहुतिः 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 पूर्णाहुतिं च कृतं मत्वा पूर्णाहुतिं च कृतं मत्वा पूर्णाहुतिं च कृतं मत्वा पूर्णाहुतिं च कृतं मत्वा समिधाष्टकेनाहुतिः चरुणा पुरुषसूक्तेन षोडशाहुतिः आज्ञाहुतिः सृष्टकृत्प्रायश्चित्ताहुतिः पूर्णाहुतिञ्च कृतं मत्वा चरुणा पुरुषसूक्तेन षोडशाहुतिः आज्ञाहुतिः सृष्टकृत्प्रायश्चित्ताहुतिः पूर्णाहुतिञ्च कृतं मत्वा समिधाष्टकेनाहुतिः चरुणा पुरुषसूक्तेन षोडशाहुतिः आज्ञाहुतिः स्विष्टकृत्प्रायश्चित्ताहुतिः पूर्णाहुतिञ्च कृतं मत्वा समिधाष्टकेनाहुतिः चरुणा पुरुषसूक्तेन षोडशाहुतिः आज्ञाहुतिः स्विष्टकृत्प्रायश्चित्ताहुतिः पूर्णाहुतिञ्च कृतं मत्वा देवमग्निस्थं यथास्थानमुद्वास्य देवमग्निस्थं यथास्थानमुद्वास्य देवमग्निस्थं यथास्थानमुद्वास्य मानसाराधनमिदं गृहाण स्वाहा मानसाराधनमिदं गृहाण स्वाहा मानसाराधनमिदं गृहाण स्वाहा इति होमफलं भगवते निवेदयेत् इति होमफलं भगवते निवेदयेत् इति होमफलं भगवते निवेदयेत् इति होमफलं भगवते निवेदयेत् नाभिपद्मस्थं भगवन्तं नाभिपद्मस्थं भगवन्तं नाभिपद्मस्थं भगवन्तं नाभिपद्मस्थं भगवन्तं पुनर्मूलेनियोजयेत् नाभिपद्मस्थं भगवन्तं पुनर्मूले नियोजयेत् नाभिपद्मस्थं भगवन्तं पुनर्मूले नियोजयेत् नाभिपद्मस्थं भगवन्तं पुनर्मूले नियोजयेत् अर्जुन देवमग्निस्थं यथास्थानमुद्वास्य मानसाराधनमिदं गृहाण स्वाहा इति होमफलं भगवते निवेदयेत् नाभिपद्मस्थं भगवन्तं पुनर्मूले नियोजयेत् देवमग्निस्थं यथास्थानमुद्वास्य मानसाराधनमिदं गृहाण स्वाहा इति होमफलं भगवते निवेदयेत् नाभिपद्मस्थं भगवन्तं पुनर्मूले नियोजयेत् देवमग्निस्थं यथास्थानमुद्वास्य मनसाराधनमिदं गृहाण मानसाराधनमिदं गृहाण स्वाहा इति होमफलं भगवते निवेदयेत् नाभिपद्मस्थं भगवन्तं पुनर्मूले नियोजयेत् देवमग्निस्थं यथास्थानमुद्वास्य मानसाराधनमिदं गृहाण स्वाहा इति होमफलं भगवते निवेदयेत् नाभिपद्मस्थं भगवन्तं पुनर्मूले नियोजयेत् त्रिकोणे कुण्डे अष्टाक्षरविद्यया नारायणात्मकं ध्यात्वा विध्वप्रक्षेपणाधाराहुतिः आज्यभागाहुतिः व्याहृत्याहुतिः इति
చతుష్టయం కృతం మత్వా ద్విశీర్షకమిత్యగ్నిం ధ్యాత్వా ఓం రం అగ్నయే నమః ఇది అగ్నిమంత్రేణ అగ్నిం గంధపుష్పాక్షరైరర్చితం మూలమంత్రేణ పరిషించితం మత్వా అగ్నిమధ్యే యోగపీఠే భగవంతం విచింత్య సమిధాష్టకేనాహుతిః త్రిగుణాతిగుణసూక్తేన షోడశాహుతిః ఆజ్యాహుతిః పుష్టకృత్ప్రాయశ్చిత్తాహుతిః పూర్ణాహుతిజమత్వకృతం మత్వా దేవమగ్నిష్టం యథాస్థానముద్వాస్య మానసారాధనమిదం గృహాణ స్వాహ ఇది నాభిపద్మస్థం భగవంతం పునర్మూరే నియోజయేత్. హృదయకమలే చిదగ్నిముత్పాద్య త్రికోణకుండే అష్టాక్షర విద్యయా నారాయణాత్మకం ధ్యాత్వా విధ్మ ప్రక్షేపణాధారాహుతిః ఆజ్యభాగాహుతిః వ్యాహృత్యాహుతిః ఇది చతుష్టయం కృతం మత్వా విశీర్షకమిత్యగ్నిం ధ్యాత్వా ఓం హ్రం అగ్నయే నమః ఇది అగ్నిమంత్రేణాగ్నిం గంధపుష్పాక్షతేరర్చితం మూలమంత్రేణ పరిషించితం మత్వా అగ్నిమధ్యే యోగపీఠే భగవంతం విచింత్య సమిధాష్టకేనాహుతిః చరుణాపురుషసూక్తేన షోడశాహుతిః ఆజ్యాహుతిః శిష్టకృత్ప్రాయశ్చిత్తాహుతిః పూర్ణాహుతిం చ కృతం మత్వా దేవమగ్నిష్టం యథాస్థానముద్వాస్య మానసారాధనమిదం గృహాణ స్వాహ ఇది హోమఫలం భగవతే నివేదయేత్. నాభిపద్మస్థం భగవంతం పునర్మూలే నియోజయేత్. హృదయకమలే చిదగ్నిముత్పాద్య త్రికోణకుండే అష్టాక్షర విద్యయా నారాయణాత్మకం ధ్యాత్వా విధ్మ ప్రక్షేపణాధారాహుతిః ఆజ్యభాగాహుతిః వ్యాహృత్యాహుతిః ఇది చతుష్టయం కృతం మత్వా విశీర్షకమిత్యగ్నిం ధ్యాత్వా ఓం హ్రం అగ్నయే నమః ఇది అగ్నిమంత్రేణాగ్నిం గంధపుష్పాక్షతేరర్చితం మూలమంత్రేణ పరిషించితం మత్వా అగ్నిమధ్యే యోగపీఠే భగవంతం విచింత్య సమిధాష్టకేనాహుతిః చరుణాపురుషసూక్తేన షోడశాహుతిః ఆజ్యాహుతిః శిష్టకృత్ప్రాయశ్చిత్తాహుతిః పూర్ణాహుతిం చ కృతం మత్వా దేవమగ్నిష్టం యథాస్థానముద్వాస్య మానసారాధనమిదం గృహాణ స్వాహ ఇతి హోమఫలం భగవతే నివేదయేత్. నాభిపద్మస్థం భగవంతం పునర్మూలే నియోజయేత్. హృదయకమలే చిదగ్నిముత్పాద్య త్రికోణకుండే అష్టాక్షర విద్యయా నారాయణాత్మకం ధ్యాత్వా విధ్మ ప్రక్షేపణాధారాహుతిః ఆజ్యభాగాహుతిః వ్యాహృత్యాహుతిః ఇది చతుష్టయం కృతం మత్వా విశీర్షకమిత్యగ్నిం ధ్యాత్వా ఓం హ్రం అగ్నయే నమః ఇతి అగ్నిమంత్రేణాగ్నిం గంధపుష్పాక్షతేరర్చితం మూలమంత్రేణ పరిషించితం మత్వా అగ్నిమధ్యే యోగపీఠే భగవంతం విచింత్య సమిధాష్టకేనాహుతిః చరుణాపురుషసూక్తేన షోడశాహుతిః ఆజ్యాహుతిః శిష్టకృత్ప్రాయశ్చిత్తాహుతిః పూర్ణాహుతిం చ కృతం మత్వా దేవమగ్నిష్టం యథాస్థానముద్వాస్య మానసారాధనమిదం గృహాణ స్వాహ ఇతి హోమఫలం భగవతే నివేదయేత్. నాభిపద్మస్థం భగవంతం పునర్మూలే నియోజయేత్. అథ కుంభకేన వాయునా అధోముఖస్థం నాభిపద్మమున్నమయ్య సముద్ఘాట్య తస్యోపరి మనసా పీఠం పరికల్ప్య తస్మిన్ వనమాలాదిదివ్యభూషణభూషితం పీతాంబరధరం చతుర్బాహుం శ్రీభూమినీలాసహితం ఉద్ధృతానేక దివ్యాయుధధరం భగవంతం మూలబేరాదాగతం ధ్యాత్వా స్వాగతం దేవదేవేశ హృత్పద్మే సన్నిధిం భజ గృహాణమానసీ పూజాం యథార్హ పరిభావితాం ఇతి మనసా విజ్ఞాప్య భగవంతం సుప్రసన్నం మత్వా సన్నిధిముద్రాం సన్నిరోధముద్రాం సాముఖ్యముద్రాం చ ప్రదర్శయన్ సంప్రార్థ్య అష్టాక్షర విద్యయా దేహే మంత్రన్యాస షడంగన్యాసో జగతం ధ్యాత్వా సంభావ్య కిరీటవనమాలాది సర్వముద్రాః మనసి ప్రదర్శ్య మధుపర్కం నివేద్య దేవం స్నానాసనే స్థితం ధ్యాత్వా అభ్యంగనాది స్నానం స్మృత్వా
ततो मानसे अलंकारासने सुखासीनं विभाव्य किरीटाद्येर्भूषितं मध्यात्वा छत्रादिधूपदीपान्तं मनसा दर्शयित्वा मानसे भोज्यासने सुखासीनं भगवन्तं संप्रार्थ्य खाद्यचोश्यलेह्य पेयादिभिर्युतं चतुर्विधमन्नं देवाय विनिवेदितं मत्वा अनन्तरं मनसि होमं कुर्यात्। हृदयकमले चिदग्निमुत्पाद्य त्रिकोणकुण्डे अष्टाक्षरविद्यया नारायणात्मकं ध्यात्वा इद्मप्रक्षेपणाधाराहुतिः आज्यभागाहुतिः व्याहृत्याहुतिः इति चतुष्टयं कृतं मत्वा द्विशीर्षकमित्यग्निं ध्यात्वा ॐ रं अग्नये नमः इति अग्निमन्त्रेणाग्निं गन्धपुष्पाक्षतेरर्चितं मूलमन्त्रेण परिषिञ्चितं मत्वा अग्निमध्ये योगपीठे भगवन्तं विचिन्त्य समिधाष्टकेनाहुतिः चरुणापुरुषसूक्तेन षोडशाहुतिः आज्याहुतिः स्विष्टकृत्प्रायश्चित्ताहुतिः पूर्णाहुतिञ्च कृतं मत्वा देवमग्निस्थं यथास्थानमुद्वास्य मानसाराधनमिदं गृहाण स्वाहा इति होमफलं भगवते निवेदयेत् नाभिपद्मस्थं भगवन्तं पुनर्मूले नियोजयेत्। अथ कुम्भकेन वायुना अधोमुखस्थं नाभिपद्ममुन्नमय्य समुद्घाट्य तस्योपरि मनसा पीठं परिकल्प्य तस्मिन् वनमालादिदिव्यभूषणभूषितं पीताम्बरधरं चतुर्बाहुं श्रीभूमिनीलासहितम् उद्धृतानेकदिव्याविधुधरं भगवन्तं मूलवेरादागतं ध्यात्वा स्वागतं देवदेवे शरत्पद्मे सन्निधिं भज पूजां यथार्ह परिभाविताम् इति मनसा विज्ञाप्य भगवन्तं सुप्रसन्नं मत्वा सन्निधिमुद्रां सन्निरोधमुद्रां साम्मुख्यमुद्रां च प्रदर्शयन् सम्प्रार्थ्य अष्टाक्षरविद्यया देहे मन्त्रन्यास षडङ्गन्यासो जगृतं ध्यात्वा सम्भाव्य किरीटवनमालादिसर्वमुद्राः मनसि प्रदर्श्य मधुपर्कन्निवेद्य देवं स्नानासने स्थितं ध्यात्वा अभ्यङ्गनादिस्नानं स्मृत्वा ततो मानसे अलङ्कारासने सुखासीनं विभाव्य किरीटाद्येर्भूषितं ध्यात्वा छत्रादिधूपदीपान्तं मनसा दर्शयित्वा मानसे भोज्यासने सुखासीनं भगवन्तं सम्प्रार्थ्य खाद्यचोश्यलेह्यपेयादिभिर्युतं चतुर्विधं मन्नं देवाय विनिवेदितं मत्वा अनन्तरं मनसि होमं कुर्यात्। हृदयकमले चिदग्निमुत्पाद्य त्रिकोणकुण्डे अष्टाक्षरविद्यया नारायणात्मकं ध्यात्वा इद्मप्रक्षेपणाधाराहुतिः आज्यभागाहुतिः व्याहृत्याहुतिः इति चतुष्टयं कृतं मत्वा द्विशीर्षकमित्यग्निं ध्यात्वा ॐ रं अग्नये नमः इति अग्निमन्त्रेणाग्निं गन्धपुष्पाक्षतेरर्चितं मूलमन्त्रेण परिषिञ्चितं मत्वा अग्निमध्ये योगपीठे भगवन्तं विचिन्त्य शिष्टकृत्प्रायश्चित्ताहुतिः पूर्णाहुतिं च कृतं मत्वा देवमग्निस्थं यथास्थानम् उद्वास्य मानसाराधनमिदं गृहाण स्वाहा इति होमफलं भगवते निवेदये नाभिपद्मस्थं भगवन्तं पुनर्मूले नियोजयेत्।